हरिः ओम् सुशान्तिर्भवतु। ओम् श्रीमन्महागणाधिपतये नमः। ओम् श्रीलक्ष्मीनारायणाभ्यां नमः। ओम् श्री उमामहेश्वराभ्यां नमः। ओम् श्रीवाणीहिरण्यगर्भाभ्यां नमः। ओम् श्री सचीपुरन्दराभ्यां नमः। ओम् श्रीमातृपितृचरणकमलेभ्यो नमः। ओम् इष्टदेवताभ्यो नमः। ओम् कुलदेवताभ्यो नमः। ओम् ग्रामदेवताभ्यो नमः। ओम् स्थानदेवताभ्यो नमः। ओम् वास्तुदेवताभ्यो नमः। ओम् सर्वेभ्यो देवेभ्यो नमः। ओम् सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम् श्री सीतारामाभ्यां नमः। ओम् श्री राधाकृष्णाभ्यां नमः। ओम् श्री हनुमते नमः। ओम् श्री सद्गुरुचरणकमलेभ्यो नमः। ओम् सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ओम् मुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः। द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संवृतश्चैव विघ्नस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अधिश्रितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्तिरेषाममङ्गलम्। येषां हृदयस्थो भगवान् मङ्गलाय तनो हरिः तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव। लक्ष्मीपदे तं स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः। येषामिन्द्रियवरस्याम हृदयस्थो जनार्दनः।